નમસ્તે, જય ભવાની, જય માતાજી. આજે શ્રી રાધિકા કૃષ્ણાષ્ટક રજૂ કરું છું. નવીન જીમૂત સમાન વર્ણં રત્નોલસત્કુંડલ શોભીકરણં મહાકિરીટાગ્રમयूरपर्णं श्रीराधिका कृष्णमहं नमामि. निधाय पाणिद्वितयेन वेणुं निजोदरे शेखर्यातरेणुं निनादयन्तं जगतौकरेणुं श्रीराधिका कृष्णमहं नमामि. विशुद्धहेमोज्ज्वलपीतवस्त्रं हतारियूथं सविनापि शस्त्रं विरथीकृतानेकसुरद्व्यस्त्रं श्रीराधिका कृष्णमहं नमामि. अधर्मतिस्यार्दितसाधुपालं सधर्मवैरासुरसङ्घकालं पुष्पादिमालं व्रजराजबालं श्रीराधिका कृष्णं नमामि. गोपीप्रियारम्भितरासखेलं रासेश्वरी रञ्जनकृत्प्रहेलं स्कन्धोलसत्कुमकुमचिह्नचेलं श्रीराधिका कृष्णं नमामि. वृन्दावने प्रीततया वसन्तं निजाश्रितानां पदोद्ध्वस्तनं गोगोपगोपीरभिनन्दयन्तं श्रीराधिका कृष्णमहं नमामि. विश्वदिशान्मन्मथदर्पहारं संसारी जीवाशयने यसारं सदैव सत्पुरुषसौख्यकारं श्रीराधिका कृष्णमहं नमामि. आनन्दी आत्मा व्रजवात्सितोकं नन्दादिसन्दर्शितदिव्यलोकं विनाशितस्वाश्रितजीवशोकं श्रीराधिका कृष्णमहं नमामि. રાધિકા કૃષ્ણાષ્ટક અહીંયા પૂર્ણ થાય છે. સ્વામિનારાયણ ભગવાનની જય, દાદા બાપુની જય, જય માતાજી, જય ભવાની. અસ્તુ.